सर्वेभ्यो सर्वेभ्यो सर्वरूपेभ्यो ओम वेदास्मेतं पुरुषं महन्तः आदित्यवर्णं तं सस्वारे सर्वानुरूपाणि देवः नामानुगत्वा अभिवर्णदास्तः तं राजिन्दुराजिन्दः अभिसिद्ध्यादिनो गृहे लक्ष्मीर्हासस्तिः मुखे दह्यमासकं सृजामसि संततिरस्तु समसंग्रहानुकुन्तः नित्यश्रीमङ्गलान्तुन्तः महालक्ष्मी महाकाली महासर्वस्वरूपिणे त्रिशक्तिस्वरूपिणे श्रीनौकारं दलदेवताभ्यो नमः। ओं हरेभ्यः वरहेभ्यः सर्वेभ्यः सर्वरूपेभ्यो ओं हिरण्यवर्णां हरिणं सौनरसत्रयां चन्द्रां लक्ष्मीं हिरण्यं ध्यातभेदममावः तामावः ध्यातभेदमर्मगामहे यस्यां हिरण्यं कामसुमृधानः कासोऽत्मानशल्यप्राकारां वाप्तां दरिद्रं पद्मे सदां पद्मवर्णः तामियौपेदिः चन्द्रां दिशरां जिसां जलिन्दं तामद्मने धर्मं प्रदज्ये आदित्यवर्णे नमोदात् परमपुरुषोऽपि महालक्ष्मी महाकाली महासरस्वती स्वरूपिणे श्री त्रिशक्ति स्वरूपनोकां दलदेवताभ्यो नमः। आनंद कर्पूर दिव्य नीराजनं समर्पयामि। అమ్మా అందరూ అలాగా ఒకసారి అలా నమస్కారం చేసుకున్నారుగా పోయి శ్రీనోకాలం తలదేవతాభ్యో నమః ఆనంద కర్పూర దివ్య నీరాజనం సమర్పయామి। అమ్మ కొద్దిగా అత్యంతలు మంత్రం పట్టుకుని అలా నమస్కారం